अथ प्रातः सूक्तम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातस्वाममुतरुद्रं हवेम प्रातर्जितं भगमग्रं हवेम वयं पुत्रमदितेर्जवितर्ता आद्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षीत्याः भगप्रणेतर्भगसत्यराद भगेमान् दियमुदपाददन्नः भगप्रणो जनयको गुरश्वेर्भगप्रणवन्तस्याम उदेदानीं भगवन्तस्याम तप्रपित्वौतमध्ये अह्ना उतोदितामगवन्सूर्यस्य भजन् देवानां समुदोऽस्याम भग एव भगवान् अस्तु देवास्तेन भयं भगवन्तस्याम अन्वा भगसर्वयुज्यो हवेति सनो भगपुर एतापवेह समद्भरायोषसो नमन्तदतिग्रावे वशुचे पदाय अर्वाचीनं वसविदं भगन्नो रथमिवाश्वा वाजिना वहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवती सदमुच्छन्तु भद्राः नतन्दुहाना विश्वतः प्रपीता यूयं पादस्वस्तिभिः सदा नः